नः श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः जनार्दनो जितामित्रः परार्थैकप्रयोजनः विश्वामित्रप्रियो दान्तः शत्रुजित्शत्रुतापनः सर्वज्ञः सर्वदेवादिशरण्यो वालिमर्दनः ज्ञानभाव्योपरिच्छेद्यो वाग्मी सत्यव्रतः शुचिः ज्ञानगम्यो दृढप्रज्ञः करध्वंसी प्रतापवान् धृतिमानात्मवान् वीरो जितः क्रोधो हरिमर्दनः विश्वरूपो विशालाक्षः प्रभुः परिवृडोऽधिपः येषः खड्गधरः श्रीमान् कौसलेयो अनसूयकः विपुलांसो महोरस्तः परमेष्टिपरायणः सत्यव्रतः सत्यसन्धो गुरुः परमधार्मिकः लोकज्ञो लोकबन्धुश्च लोकात्मा लोककृत्परः अनादिर्भगवान् सेव्यः जितमायो रघुर्ध्वः रामो दयाकरो दक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः सुन्दरः पीतवासाश्च सूत्रकारः पुरातनः सौम्यो महर्षिः कोदण्डी सर्वज्ञः सर्वगोचरः कविः सुग्रीववरदः सर्वपुण्यादिकप्रदः भव्यो जितारिषड्वर्गो महोदरो घनाशनः सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः अकल्मषश्चतुर्बाहुः सर्वावासो दुरासनः स्मितभाषी निवृत्तात्मा स्मृतिमान् वीर्यवान् प्रभुः धीरोदात्तो घनश्यामः सर्वायुधविशारदः आध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रजः सर्वतीर्थमयुः शूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः वर्णाश्रम